वंदे वृंदावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। नमस्कारः। अद्य वयं सुबर्थः इति विषयं पश्यामः। सुबर्थः इति विषयं यदा पश्यामः तदा किञ्चित् तिङर्थमपि पश्यामः। भवन्तः जानन्ति किं नाम पदम् इति पृच्छ्यते चेत् पाणिनिः उत्तरयति यत् सुतिङन्तं पदम् इति सूत्रेण सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति तस्य सूत्रस्य अर्थः। प्रातिपदिकात् उपरि सुप् भवति। सुप् नाम कः प्रत्ययः इति चेत् सौजसमोष्ठष्ठाभ्यां भिस्ङेभ्यां भ्यस् ङसिभ्यां भ्यस् ङसोसां ञो सुप् इति एकं सूत्रम्। तत्र सूत्रे 21 प्रत्ययाः उक्ताः सन्ति। सु औ जस् औट् शस् टा भ्यां भिस् ङे भ्यां भ्यस् ङसि भ्यां भ्यस् ङस् ओस् आम् ङि ओ ओस् सुप् इति 21 प्रत्ययाः भवन्ति। एतेषां प्रत्ययानां सुप् इति नाम। भवन्तः इदमपि जानन्ति संस्कृतभाषायाम् एकवचनं द्विवचनं बहुवचनम् इति एकैकस्यामपि विभक्तौ भवति। तर्हि किमायाति? प्रथमा विभक्तौ त्रयः प्रत्ययाः, द्वितीया विभक्तौ त्रयः प्रत्ययाः, एवं रीत्या भवति। अत्र प्रातिपदिकम् इति नाम यस्मात् सुप् उत्पद्यते। तत्र सुबुत्पत्तिः इति प्रयोगः वैयाकरणैः क्रियते। यस्मात् सुप् भवति तस्य प्रातिपदिकम् इति नाम। रामः इति वर्तते। तत्र राम इति प्रातिपदिकं, तदुपरि सु प्रत्ययः भवति। वयं तु इदानीम् एकं कार्यं कुर्मः। सु औ जस् इत्यस्ति किल, एतेषाम् एकैकस्य अर्थं न वर्णयामः, विभक्त्यर्थं वर्णयामः। तद् अस्माकम् अपेक्षितं। प्रथमा विभक्तेः कः अर्थः, द्वितीया विभक्तेः कः अर्थः इति विभक्त्यर्थ विषये वदामः। विभक्त्यर्थः ज्ञातव्यश्चेत् बहवः ग्रन्थाः सन्ति। भाट्टरहस्यम् अस्ति मीमांसा शास्त्रे। न्याय सिद्धान्ते विभक्त्यर्थ निर्णयः, पदवाक्यरत्नाकरः, शब्दशक्ति प्रकाशिका, व्युत्पत्तिवादः इत्यादयः बहवः ग्रन्थाः सन्ति। नागेश भट्टेन
लघुमञ्जूषायां सुबर्थ प्रकरणमेव कृतम् अस्ति। एवं विभक्त्यर्थः कः इति विषये बहवः ग्रन्थाः लभ्यन्ते। अत्र कश्चन विशेषः वर्तते, संबोधन प्रथमा इति वर्तते किल। तत्र का विभक्ति भवति इति चेत् प्रथमा विभक्तिरेव भवति। प्रथमा विभक्तेः ये त्रयः प्रत्ययाः ते एव संबोधन विभक्ति स्थलेपि भवन्ति। हे राम, हे रामौ, हे रामाः इति। तत्र हे इति केवलम् उपपादनार्थं वर्तते। राम, रामौ, रामाः इत्येव वक्तुं शक्यते। तत्र एकवचनस्य संबुद्धिः इति नाम। एकवचनं संबुद्धिः इति सूत्रमस्ति। एकवचनस्य एकत्वमर्थः, द्विवचनस्य द्वित्वमर्थः, बहुवचनस्य बहुत्वमर्थः। द्वेकयोः द्विवचनैकवचने बहुषु बहुवचनम् इति सूत्रं द्रष्टव्यम्। इदानीं वयं चैत्रः ग्रामं गच्छति, मास्तु रामः एव भवतु, रामः ग्रामं गच्छति इति प्रयोगः वर्तते। तत्र कथं शाब्दबोधः इति पश्यामः। शाब्दबोधः इति तु शाब्दबोधाकार प्रकरणे तु वक्ष्यते। विभक्त्यर्थः कः इति पश्यामः। राम पदात् उपरि प्रथमा विभक्तिरस्ति, ग्राम पदात् उपरि द्वितीया विभक्तिरस्ति। प्रथमा विभक्तेः कः अर्थः इति चेत् नैयायिकाः वदन्ति प्रथमा विभक्तेः विभक्तित्वेन कोऽपि अर्थः नास्ति। एकवचनम् इति कृत्वा एकत्वम् अर्थः, द्विवचनम् इति कृत्वा द्वित्वम् अर्थः। परन्तु प्रथमा विभक्तेः कोऽपि अन्यः अर्थः तावत् विभक्तेः अर्थः भवति। षष्ठी विभक्तिः वर्तते किल, तत्र षष्ठी शेषे इति सूत्रम्। उक्तात् अन्यः शेषः। कारक भिन्ने अर्थे षष्ठी विभक्तिर्भवति। कारक भिन्ने अर्थे षष्ठी विभक्तिर्भवति इति तस्य सूत्रस्य अर्थः। तर्हि अन्याः विभक्तयः षट् विभक्तयः। षण्णाम् अपि विभक्तीनाम् एकं कारकम् अर्थः। प्रथमा विभक्तेः कर्तृकारकम् अर्थः, द्वितीया विभक्तेः कर्मकारकम् अर्थः, तृतीया विभक्तेः करणकारकम् अर्थः, चतुर्थ्याः विभक्तेः संप्रदानकारकम् अर्थः, पंचमी विभक्तेः अपादानकारकम् अर्थः, षष्ठ्यास्तु कारकम् नार्थः, सप्तम्याः अधिकरणम् अर्थः कारकम् इति सामान्यतः वदन्ति। तथैव भगवता पाणिनिना तत्र सूत्रितम्। कर्तृकरणयोः तृतीया, कर्मणि द्वितीया, तत्र संप्रदाने चतुर्थी, चतुर्थी संप्रदाने, एवं रीत्या अत्र भगवता पाणिनिना अर्थाः उक्ताः।
इदानीं प्रश्नः प्रथमा विभक्तेः कः अर्थः रामः ग्रामं गच्छति रामः कर्तृकारकं कारकं नाम क्रिया निमित्तम् इति स्वीकुर्वन्तु क्रियायां यत् निमित्तं भवति तत् कारकम् इति स्वीकरोतु बहूनि लक्षणानि सन्ति निमित्तं कारकम् इति स्वीकरोतु कर्ता तु क्रियां प्रति अपेक्षितः एवञ्च कर्तृकारकं रामः तर्हि रामः इत्यत्र या विभक्तिरस्ति तस्याः विभक्तेः कर्तृकारकम् अर्थः इति वक्तुं शक्यते किल वक्तुं शक्यते तत्र कात्यायनः अभिहिते प्रथमा इत्युक्तवान् अभिहितकारकवाचिनी प्रथमा इत्युक्तवान् अभिहितकारकवाचिनी प्रथमा इति कात्यायनः उक्तवान् नाम उदाहरणरूपेण वदामि रामः गच्छति इत्यत्र तिङ् अस्ति ति यथा वा प्रातिपदिकादुपरि वर्तमानस्य प्रत्ययस्य सुप् इति नाम तथा क्रियापदस्य उत्तरं वर्तमानस्य प्रत्ययस्य तिङ् इति नाम प्रकृतस्थले क्रियापदस्य उत्तरं वर्तमानः प्रत्ययः सर्वोऽपि तिङ् नास्ति पाचकः इति उच्यते तत्र तु अक इति भवति तस्य तिङ् इति नाम नास्ति प्रकृते पश्यामः पचति इत्यत्र पच धातुः तिङ् वर्तते प्रकृते गच्छति इत्यत्र गमु धातुः तिङ् अस्ति तिङ् प्रत्ययेन यत् अभिहितम् उक्तं कारकं तत् कारकं प्रथमा विभक्तेः अर्थः इति आचार्यः वदति कात्यायनः तर्हि रामः ग्रामं गच्छति इत्यत्र प्रथमा विभक्तेः कर्तृकारकम् अर्थः इति तस्य अभिप्रायः पाणिनिस्तु आचार्यः प्रथमा विभक्तेः प्रातिपदिकार्थः अर्थः इति आह प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रस्य बहु व्याख्यानं वर्तते निष्कृष्टार्थः अयं भवति प्रातिपदिकस्य योर्थः सः अर्थः प्रथमा विभक्तेः रामः इत्यत्र रामपदोत्तरं प्रथमा विभक्तिः वर्तते तस्याः विभक्तेः रामः अर्थः इति तस्य मतम् मीमांसकाः खण्डदेवाचार्याः मतद्वयमपि भाटरहस्ये प्रतिपादयन्ति पाणिनिमतं वररुचिमतं च तत्र स्पष्टतया प्रतिपादयति खण्डदेवाचार्यः एवमस्ति नैयायिकाः किं वदन्ति इति चेत् कर्तृकारकं प्रथमा विभक्तेः नार्थः कर्तृकारकं नाम कर्तृत्वम् इति स्वीकुर्वन्तु कर्तृकारकं नाम कर्ता एव परन्तु एते तु
कर्तृत्वम् अर्थः इति वदन्ति। कर्तृत्वञ्च कृतिरेव। इयं कृतिः तिङा अभिहिता वर्तते चेत् पुनः प्रथमा विभक्तेः किमर्थं कर्तृत्वम् अर्थः इति वक्तव्यम्? उक्तार्थानाम् अप्रयोगः। मया पूर्वम् अयं न्यायः उक्तः। गच्छति इत्यत्र तिङा कर्तृत्वम् उक्तं चेत् पुनः रामः इत्यत्र प्रथमा विभक्त्या कर्तृत्वं किमर्थं वक्तव्यम् इति। तत्र मीमांसकाः वदन्ति तत्र गमनकर्तृत्वम् उच्यते, रामनिष्ठं गमनकर्तृत्वम् इति कथं ज्ञायते, अतः कर्तृत्वम् अत्र उच्यते इत्यादिकं ते वदन्ति। तदुपरि विचाराः भवन्ति। मया तु अद्य विचाराः न क्रियन्ते, प्रमेयमात्रम् उच्यते। रामः इत्यत्र प्रथमा विभक्तेः अर्थः कोऽपि नास्ति, संख्या तु अर्थः वर्तते एव। तद्भिन्नः अर्थः नास्ति इति नैयायिकाः निरूपयन्ति। एवं स्थितिरस्ति। अनन्तरं द्वितीया विभक्तिः ग्रामम् इत्यत्र द्वितीया विभक्तिरस्ति। कर्मणि द्वितीया इति सूत्रमस्ति। कर्म अर्थः इति वैयाकरणाः वदन्ति। नैयायिकास्तु मीमांसकाश्च कर्मत्वम् अर्थः इति वदन्ति। मया अन्तः न गम्यते। संपूर्ण व्युत्पत्तिवाद ग्रन्थः सुबर्थ निरूपणानन्तरं तिङर्थ निरूपणपरः। अतः सर्वं तु वक्तुं न शक्यते। अतः कठिनतया मया नोच्यते, केवलं सुबर्थ कः इत्येव उच्यते। प्रश्नकरणकाले भवन्तः पृच्छन्तु, यथाशक्ति अहं वदामि। यथा केचन तादृशग्रन्थान् पठित्वा आगतवन्तः स्युः। तत्र हरिकारिकाम् अहं न जानामि, अन्यत्र तु पृच्छन्तु। महाभाष्यमपि न जानामि। इदानीं किमस्ति, कर्मत्वम् अर्थः इत्युक्तम्। ग्रामनिष्ठ कर्मत्वम्। ग्रामनिष्ठ कर्मत्वं नाम ग्रामं गच्छति इत्यत्र ग्रामे कर्मत्वम् अस्ति। कर्मत्वं नाम तत्र क्रियया यत् फलं भवति तत् फलं यत्र भवति तत् कर्म। क्रियाजन्य फलशालित्वं कर्मत्वम् इति वदन्ति। सामान्यतः सर्वेपि ग्रान्थिकाः क्रियाजन्य फलशालित्वं कर्मत्वं। क्रियया यत् फलं भवति तत् फलं यत्र भवति तत् कर्म। पश्यतु, गच्छति कश्चित्। गमनं नाम संयोगानुकूल व्यापारः, संयोगजनक व्यापारः। अनेन व्यापारेण किं भवति? संयोगो भवति। अयं संयोगः केन साकं भवति? ग्रामेण साकं भवति। क्रियाजन्य संयोगः कुत्र भवति? ग्रामे भवति। अतः ग्रामः कर्म भवति इति एतेषाम् आश्रयः। क्रियाजन्य फलाश्रयः कर्म इति। अत्र तु सर्वेपि समान अभिप्रायाः। प्रकृतम् अनुसरामि। कर्मत्वं नाम क्रियाजन्य फलशालित्वम्। अत्र खण्डदेवाचार्यः वदति क्रियाजन्य फलशालित्वं न कर्मत्वं। तदपेक्षया कर्मत्वम् अखण्डोपाधिः।
अखंडोपाधिर्नाम जाति तुल्यो धर्म तस्य निरूपणं न कर्तव्यम्। अखंडोपाधिर्नाम जाति तुल्यः धर्म तस्य निरूपणं न कर्तव्यम्। घटत्वं नाम किम् इति कोऽपि पृच्छति वा? घटत्वं जातिः, परन्तु उपाधिः चेत् उपाधिः मूर्तत्वम् उपाधिः इत्युक्तौ किं नाम मूर्तत्वम् इति पृच्छति। परिच्छिन्न परिमाणवत्वं क्रियाश्रयत्वम् इति तत्र निरूपणं कर्तव्यं भवति। कर्मत्वं करणत्वं संप्रदानत्वं सर्वमपि अखंडोपाधि रूपम् इति खंडदेवाचार्यस्य अभिप्रायः। परन्तु सः इदं वदति क्रियाजन्य फलशालित्व समन्वयतः कश्चित् धर्मः। समन्वयत्वं नाम भवद्भिः ज्ञायते। क्रियाजन्य फलशालित्वं यत्र यत्र अस्ति तत्र तत्र वर्तमानः अयं धर्मः। अयं धर्मः यत्र यत्र अस्ति तत्र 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 क्रियाजन्य फलशालित्वम् अस्ति इति। तथा च क्रियाजन्य फलशालित्व समन्वयतः धर्मः कर्मत्वम् इति खंडदेवाचार्यः वदन्ति। इदञ्च कर्मत्वं द्वितीया विभक्तेः अर्थः इति आचार्यस्य अभिप्रायः। नैयायिकास्तु कर्मत्वम् अर्थः इति वदन्तोपि क्रिया धातुतो लभ्यते। धातोरर्थ क्रिया फलम् एव द्वितीयायाः अर्थः। अनन्यलभ्यः शब्दार्थः इति न्यायात् इति वदन्ति। नैयायिकमते प्राचीन नैयायिकमते फलं द्वितीया विभक्त्यर्थः। नवीन नैयायिकमते फल विशिष्ट व्यापारः धात्वर्थः। केवलं द्वितीयायाः आधेयत्वम् अर्थः इति उच्यते। तत्र कश्चन प्रश्नः कृतः, कर्मणि द्वितीया इति आचार्यः वदति पाणिनिः। कर्मत्वे द्वितीया इति अर्थवर्णनं कथंचित् क्रियताम्। भावप्रधान निर्देशः इति शास्त्रे उच्यते। भावप्रधान निर्देशः इति शब्दः भवद्भिः श्रुतः स्यात्। तत्र कश्चन शब्दः प्रयुज्यते, तस्य तात्पर्यं व्यक्तौ नास्ति धर्मे। एकम् उदाहरणं वदामि। अणु परिमाणम् इत्युच्यते। अणु वस्तु, अणु न परिमाणं, तर्हि अणुशब्दस्य अणुत्वम् अर्थः। अणुशब्दस्य अणुत्वम् अर्थः अयं भावप्रधान निर्देशः। एवञ्च कर्मत्वम् अर्थः इति उच्यताम्। कथम् आधेयत्वम् अर्थः इति उच्यते। आधेयत्वं नाम वृत्तित्वम्। कथम् अर्थः इति उच्यते इति चेत् न पाणिनि सम्मतिः अत्र अस्ति। कर्मणि फलनिष्ठ आधेयत्व अन्वयिनि सति तदुत्तरं द्वितीया इति तदर्थत्वात् इति लिखितमस्ति। कर्मणि ग्रामे फलनिष्ठं यत् आधेयत्वं ग्रामवृत्तित्वं तादृशः अन्वेति इत्युच्यते किल। ग्रामः अन्वेति चेत् तदुत्तरं ग्रामवाचकपदोत्तरं द्वितीया इति व्याख्यानं व्युत्पत्तिवादे वर्तते। एवं तृतीया विभक्तिः दृश्यते न। इदानीं तृतीया विभक्तेः कः अर्थः? तृतीया विभक्तेः करणत्वं कर्तृत्वं च अर्थः। कर्तृकरणयोः तृतीया।
कर्तृत्वं करणत्वं च अर्थः इति नैयायिकाः, कर्ता करणं च अर्थः इति वैयाकरणाः, कर्तृत्वं करणत्वं च अखण्डोपाधि अर्थः इति मीमांसकाः इति अत्र विवेकः कर्तव्यः। किं नाम कर्तृत्वम् इति चेत् तत्रापि बहवः परिष्काराः सन्ति। धातु उपात्त व्यापाराश्रयत्वं कर्तृत्वम् इति वैयाकरणाः वदन्ति। ते किमर्थं तथा वदन्ति इति अनन्तरं वदामि। कर्तृत्वं नाम कृतिमत्वं प्रयत्नाश्रयत्वम् इति नैयायिकाः परिष्कारः उच्यते मया। समभिव्याहृत क्रियाकारकान्तर व्यापार अनधीन तत्क्रियानुकूल व्यापाराश्रयत्वं कर्तृत्वं पारिभाषिकं स्वतन्त्रः कर्ता इति सूत्रमस्ति। स्वतन्त्रः कर्ता इति सूत्रं, तत् सूत्रस्य अर्थवर्णनकाले गदाधर भट्टाचार्यैः एवमेव उक्तमस्ति। अस्य अर्थः कोऽपि कठिनः नास्ति। रामः ग्रामं पद्भ्यां गच्छति। समभिव्याहृत क्रिया गमन क्रिया तत्र कारकान्तरं वर्तते। पद्भ्याम् इति पादरूपकारकम्, अनन्तरं ग्रामरूपकारकम्। तद्व्यापार अनधीन तद्व्यापार अधीन व्यापारः रामे नास्ति। रामव्यापारेण अन्यत्र व्यापारः भवति, कर्तृव्यापारेण अन्यत्र व्यापारः भवति। कर्तरि अन्य व्यापारेण व्यापारः न भवति। तथा भवति चेत् सः कर्ता न भवति इति तत्र व्याख्यातं वर्तते। परन्तु नैयायिकमते कृत्याश्रयत्वं कर्तृत्वम् इति स्वीक्रियते। मया अत्र उक्तः परिष्कारः स्वतन्त्रः कर्ता इत्यत्र उक्तः परिष्कारः। इदमेव वैयाकरणैः धातुपात्त व्यापाराश्रयत्वम् इति उच्यते। वैयाकरणमते किं भवति, धातोः सर्वेपि व्यापाराः अर्थः, सर्वेपि व्यापाराः नाम यत् यत् कारकम् अत्र वर्तते, षट् कारकाणि उक्तानि किल, तस्य तस्य कारकस्य यः यः अर्थः व्यापारः क्षन्तव्यं, तस्य तस्य कारकस्य यः यः व्यापारः सः सर्वोऽपि व्यापारः धातोः अर्थः। वयं किं चिन्तयामः, रामः ग्रामं गच्छति, रामः ग्रामं गच्छति इत्यत्र वयं किं चिन्तयामः, गमनं नाम रामस्य व्यापारः इति चिन्तयामः। इदं सत्यमपि, परन्तु वैयाकरणाः वदन्ति गमुधातुना यो व्यापारः उच्यते सः व्यापारः कर्तुरेव व्यापारः इति निर्बन्धो नास्ति। सर्वेषां कारकाणां व्यापाराः तत्र विशिष्य उच्यन्ते। तर्हि यदा यः यस्य व्यापारः विवक्ष्यते तदा सः कर्ता। स्थालीस्थे व्यापारे स्थाली स्वतंत्रा इत्युक्तवान् भाष्यकारः। स्थाली पचति, पचति नाम पाकक्रिया कर्ता इत्यर्थः। पाकक्रिया कुत्र वर्तते, कर्तरि वर्तते। स्थाली पचति इति कथम् इति चेत् तदानीं पाकक्रियापदेन स्थाल्यां या क्रिया वर्तते सा क्रिया विवक्ष्यते इति तेषां मतम्। परन्तु एकस्मिन् समये सर्वेषां तत्र कर्तृत्वं विवक्षितुं न शक्यते। स्थाली देवदत्तः, भूतलं क्षन्तव्यं, स्थाली देवदत्तः विप्रः पचति इति न भवति।
देवदत्तः स्थाल्यां विप्राय पचति। ओदनं पचति इति प्रयोगः प्रामाणिकः। एकस्मिन् समये कर्तृत्वेन एकस्यैव कारकस्य विवक्षा भवति। स्थाली देवदत्तः ओदनः पचति इति प्रयोगः नास्ति इत्यादिकम् अस्माभिः अत्र द्रष्टव्यम्। करणकारकम् इति एकं वर्तते। करणकारकं नाम कर्तृव्यापारेण यः व्यापारो जायते तादृश व्यापारवत् कारणं करणं भवति। काष्ठैः पचति इति उदाहरणं। तत्र काष्ठानि पाकक्रियायां करणानि भवन्ति। काष्ठानि पाकक्रियायां करणानि भवन्ति। कथं? ज्वाला द्वारा पाके ज्वालेव काष्ठानां पदार्थ प्रतिपादनम् इति भट्टवार्तिकम्। काष्ठानि ज्वाला द्वारा पाकं प्रति करणं व्यापारवत् कारणं करणं। व्यापारो नाम द्वारं। तथा च काष्ठैः पचति इत्यत्र काष्ठानां भवति करणत्वं। काष्ठानां करणत्वं भवति। अनन्तरं संप्रदानं। संप्रदानम् इति चतुर्थी भक्तेः अर्थः। विप्राय गां ददाति। किं नाम संप्रदानत्वम् इति चेत् क्रियाजन्य फलभागित्वेन उद्देश्यत्वम् इति वदन्ति। क्रियाजन्य फल भागित्वेन उद्देश्यत्वं। पश्यतु, विप्राय गां ददाति। गां ददाति तत्र दानं नाम स्वत्वजनक व्यापारः। क्रियया किं भवति? अन्यस्य कृते स्वत्वं भवति। अन्य निरूपितं स्वत्वम् इति व्यवहारः वर्तते। अन्यस्य कृते स्वत्वं भवति। क्रियाजन्यं फलं स्वत्वं। स्वत्व निरूपकत्वेन, स्वत्व निरूपकत्वं नाम धनस्वामित्वं। धनस्वामित्वेन उद्देश्यः कः? विप्रः। तत्र भवन्तः जानन्ति एव, स्वस्वत्व ध्वंस विशिष्ट परस्वत्व अनुकूल व्यापारः इति उच्यते। स्वस्वत्व ध्वंसः भवति चेत्, उपेक्षा भवति चेत् तदानीं ददाति इति नोच्यते। भवन्तः जानन्ति, अस्माकं न्यायालयेषु तत्र बहवः तत्र वस्तुविशेषाः सन्ति। भूमिः, धनम्, एतत् सर्वं केनापि अनपेक्षितं वर्तते। कश्चन बहु धनवान् भवति, कस्यापि सविधे अनुक्त्वा सः म्रियते, तत् धनं सर्वकारस्य विधे गच्छति। तत्र ददाति इति व्यवहारः नास्ति। स्वस्वत्व ध्वंसो जातः परन्तु न ददाति। परस्वत्वजनक व्यापारः भवति। परस्वत्वजनक व्यापारः अपेक्षितः। परस्वत्वं तत्र जननीयं भवति इति स्थितिः। तत्र अस्य अयं स्वामी भवतु, अस्याः गोः अयं स्वामी भवतु इति
इच्छा वर्तते तदानीं सः विप्रः विप्राय गां ददाति इत्यत्र विप्रः तत्र संप्रदानं भवति संप्रदानत्वम् इति वा चतुर्थ्याः अर्थः अत्रापि महान् विचारः वर्तते तत्र पश्यतु स्वत्व निरूपकत्वम् इत्येव वक्तुं शक्यते स्वत्व भागित्वेन उद्देश्यते इति चेत् पश्यतु कश्चन देवदत्तः चैत्राय 100 रूप्यकाणि दत्तवान् सः तानि रूप्यकाणि स्वीकृतवान् चैत्रस्य पत्नी वर्तते तस्यै इदं धनं न दत्तम् यः दत्तवान् सोऽपि चैत्रपत्न्यै न दत्तवान् चैत्रस्य सविधे एव दत्तवान् परन्तु धर्मशास्त्रं किम् अस्ति पत्युः यत् धनं तत् धनं पत्न्याः अपि धनम् इति धर्मशास्त्रं वदति पत्न्याः कृते दातव्यम् इति कोऽपि निर्बन्धः नास्ति न दीयते चेदपि तस्याः धनमेव तर्हि तत् स्वामित्वं यथा चैत्रस्य अस्ति चैत्रपत्न्याः अपि अस्ति किल तर्हि चैत्रपत्न्यै दत्तम् इति व्यवहारः स्यात् अतः एवम् उच्यते उद्देश्यत्वं यः जनः ददाति सः चैत्रपत्नीम् उद्दिश्य न ददाति चैत्रम् उद्दिश्य ददाति अतः चैत्र एव संप्रदानम् इति वर्तते तर्हि श्राद्धे पितरम् उद्दिश्य अन्नं दीयते परन्तु अन्नं के स्वीकुर्वन्ति ब्राह्मणाः स्वीकुर्वन्ति इति मन्यते तर्हि तत्र ब्राह्मणानां संप्रदानत्वम् अस्ति वा न वा इति विचारः सः विचारः महान् अस्ति तत्र शूलपाणिः इति कश्चन आचार्यः सः धर्मशास्त्रज्ञः तेन कश्चन निर्णयः कृतः तत्सर्वं ग्रन्थे भवद्भिः द्रष्टव्यम् संप्रदानत्वं तु मुख्यं मया उक्तमस्ति परन्तु ददाति इति प्रयोगः अस्ति हन्तुः पृष्ठं ददाति रजकस्य वस्त्रं ददाति इत्यादौ मुख्य संप्रदानत्वं नास्ति परन्तु धारे उत्तमवर्णः इति सूत्रमस्ति विप्राय 100 धारयति तत्र विप्रस्य संप्रदानत्वम् अस्ति इत्यादिकं बहु तत्र चिन्तनीयम् अस्ति एवं अन्येषु करणादि बोधक विभक्ति स्थलेपि बहुनि सूत्राणि सन्ति हेतौ इति सूत्रमस्ति तृतीया विभक्ति विषये तदर्थवर्णनम् अस्ति यत् सर्वं बहु वर्तते मया सामान्यतः तत्र निरूपणं क्रियते पंचमी विभक्तिः अपादाने भवति अपादानं नाम अवधिः विभागः यस्मात् भवति तस्य अपादानम् इति नाम ध्रुवमपाये पादानं प्रथमतः आचार्यः पाणिनिः अपादानमेव उक्तवान् अतएव अपादानम् अन्यानि कारकाणि बाधन्ते इति वदन्ति अपादान संप्रदान करणाधार कर्मणां कर्तुश्चोभय संप्राप्तौ परमेव प्रवर्तते इति कश्चन श्लोकः
अपादान विषयः एव प्रथमतः पाणिनिना उदाहृतः। अस्तु प्रकृतम् आगच्छामि। अपादानं नाम ध्रुवम् अपाये अपादानम्। अपाये यत् उदासीनं भवति ध्रुवं भवति तत् अपादानं भवति। अपायो नाम प्रच्युतिः। तत्र वृक्षात् पर्णं पतति, वृक्षः अपादानं। परन्तु कारिका प्रसिद्धा वर्तते किल, किमस्ति अपाये यद् उदासीनं चलं वा यदि वा चलं। तत्र ध्रुवं नाम अचलम् इत्यर्थः। कदाचित् चलमपि भवति, धावति पतति। सः चलति, अन्यः पुरुषः पतति। अनेन किम् आगतम्, एतेन किम् आगतम् इति चेत् प्रच्युतौ जातायां यत् अवधिभूतं भवति, यस्मात् प्रच्युतिः भवति तत् अपादानं भवति। वृक्षात् पर्णं पतति इति उदाहरणं वर्तते। अत्रापि बहूनि उदाहरणानि वर्तन्ते। वृक्षाद् विभजते इत्यपि वर्तते। अनन्तरं बहूनि सूत्राण्यपि अत्र प्रकरणे सन्ति। अपादानं त्रिविधं भवति इत्यपि उक्तमस्ति वैयाकरणैः। निर्दिष्टविषयं किञ्चित्, निर्दिष्टविषयं किञ्चित् इति उक्तमस्ति। निर्दिष्टविषयम् उपात्तविषयम्, उपात्तविषयं किञ्चित्, निर्दिष्टविषयं तथा अपेक्षितक्रियञ्चेति त्रिधापादानमुच्यते इति। विषयो नाम अवधिता निरूपकः। तत्र अवधित्वं कस्यचित् अस्ति। यं पदार्थं प्रति अवधित्वं भवति सः पदार्थः विषयः। पश्यन्तु, वृक्षात् पर्णं पतति इति एकम् उदाहरणं। कुत्रचित् उपात्तविषयत्वम् अत्र वर्तते। उपात्तविषयत्वं नाम अवधिता निरूपकः पदार्थः अत्र उपात्तः भवति। कुत्रचित् तथा नास्ति। वलाहकात् विद्योतते विद्युत्, तत्र निःसृत्य इति वक्तव्यम्। वलाहकात् निःसृत्य, वलाहकः नाम मेघः किमन्ये, वलाहकात् निःसृत्य इति। वलाहकात् विद्योतते विद्युत् इत्यत्र निःसृत्य इति वक्तव्यम्। अपेक्षितक्रियम् इति वर्तते। क्रियायाः अपेक्षा वर्तते। माथुराः स्नौघ्येभ्यः आढ्यतराः इति उच्यते। तत्र क्रियापदं तु वक्तव्यम्। अस्मादयं तारः इत्यत्र तु अन्यत् सूत्रं प्रवर्तते। पंचमी विभक्ति इत्यादिकं तु वैयाकरणानां तत्र महान् विचारविषयः वर्तते। अस्तु, अपादानं त्रिविधं भवति। उपात्तविषयं किञ्चित्, निर्दिष्टविषयं तथा अपेक्षितक्रियं चेति त्रिधापादानम् उच्यते इति उक्तमस्ति। अनन्तरं षष्ठी विभक्तिर्भवति। एतानि कारकाणि यदा सम्बन्धत्वेन विवक्षितानि तदानीं षष्ठी विभक्तिर्भवति। सम्बन्धत्वेन विवक्षायां षष्ठी विभक्तिर्भवति। तत्रापि निर्बन्धाः सन्ति। सर्वथा षष्ठी न भवति। सर्वत्र षष्ठी न भवति। पश्यतु, रामस्य वासः इत्युच्यते। वासः नाम
वस धातोः अर्थः वसतिः इत्यर्थः। रामकर्तृकः वासः इति अर्थे उच्यते। वासः नाम वासः वासति वासांसि इति वस्त्रमपि भवितुमर्हति। अत्र तु रामकर्तृकं भवनम् इत्यर्थः भवति। तत्र तु रामस्य इति षष्ठी विभक्ति कथं भवति? रामस्य यद् कर्तृत्वम् अस्ति तत् सम्बन्धत्वेन विवक्षितम्। अन्येपि षष्ठ्यर्थाः बहवः सम्बन्धाः सन्ति। शेषे इति यद्यपि उक्तमस्ति बहवः सम्बन्धाः सन्ति। 100 षष्ठ्यर्थाः इति वदन्ति, परन्तु 100 इति कोऽपि निर्बन्धः नास्ति। सम्बन्धः षष्ठ्यर्थः इति वदन्ति। तत्र अपवादाः भवन्ति। तत्र षष्ठी प्रकरणे बहूनि सूत्राणि यतश्च निर्धारणमिति प्रसिद्धं सूत्रं वर्तते। अनन्तरं जगतः कर्ता कृष्णः इति उदाहरणप्रतिपादनार्थं तत्र कृद्योगे षष्ठी विहिता वर्तते। षष्ठी विभक्तिः कृत् प्रत्यययोगे कर्तृकर्मणोः कृति इति सूत्रमस्ति। तदुपरि विचारः ग्रन्थेषु वर्तते। सप्तमी विभक्तिः प्रसिद्धा। सप्तमी विभक्तिः भूतले घटः अस्ति। अत्र किञ्चित् स्वारस्यमस्ति। भूतले घटः अस्ति इति वदामः किल। भूतले घटः वस्तुतः अस्ति, चिन्ता नास्ति। चैत्रः गृहे पचति इत्यत्र कथम्? पाकक्रिया गृहे नास्ति किल। पाकक्रिया चैत्रते। पाकक्रिया चैत्रे पाकक्रिया नास्ति किल इति चेत् तत्र गदाधर भट्टाचार्यः उक्तवान् सत्यं पाकक्रिया चैत्रे वर्तते गृहे नास्ति तर्हि कश्चन परंपरा संबद्धः वक्तव्यः इति। परन्तु जगदीश तर्कालंकारः शब्दशक्ति प्रकाशिकायाम् एवं अवदत्। तत्र कश्चन स्वरूप संबंधः गृहे पचति इति अनुभव साक्षिकः कश्चन स्वरूप संबंधः स्वीकर्तव्यः इति सः आचार्यः उक्तवान्। भवतु तत्र अधिकरणम् अधिकरणत्वं वा सप्तम्यर्थः सप्तम्यधिकरणे च इति सूत्रम्। चकारः वर्तते किल। चकारः अकारक विभक्तिम् अपि संगृह्णाति इति वदन्ति। तत्र नैयायिक मते अवच्छेदकत्वं सप्तम्यर्थः इति वदन्ति। वृक्षे मूले पिपीलिका संयोगः इति उच्यते। मूलम् अवच्छेदकं भवति। अवच्छेदकं नाम तत्र व्यावर्तक प्रदेशः, उपाधि भूतः प्रदेशः। तत्र अवच्छेदकत्वं मूले इति सप्तम्याः अर्थः। अयम् अर्थः कथं भवितुमर्हति इति पृच्छ्यते। सप्तम्याः अवच्छेदकत्वम् अर्थः इति कथने किमस्ति सूत्रम् इति चेत् अत्र नैयायिकानां समाधानं वर्तते। अधिकरणे च इति चकारेण अवच्छेदकत्वम् अपि सप्तम्यर्थः इति ज्ञायते इति। अस्मिन्नपि प्रकरणे तत्र निमित्तात् कर्मयोगे यस्य च भावेन भावलक्षणम् इत्यादीनि
विशेष विचार आस्पदानि सूत्राणि वर्तन्ते। अनन्तरं संबोधन प्रथमा वर्तते। तत्र संबोध्यत्वम् अर्थः राम अत्र आयाहि इति वदति इति मन्यता। राम इति संबोधन प्रथमया संबोध्यत्वम् उच्यते। किं नाम संबोध्यत्वम् इति चेत् प्रकृत वाक्यजन्य बोध आश्रयत्वेन इच्छा विषयत्वम्। अहम् उपपादनं करोमि। अहम् एकं वाक्यं वदामि। अस्माद् वाक्यात् शब्दबोधः यस्य भवतु इति अहम् इच्छामि सः संबोध्य। तत्र बहवः सन्ति। अहं कमपि श्वः गृहं प्रति आगच्छ, भोजनार्थम् आगच्छ इति वदामि। तत्र चत्वारः पञ्च वा सन्ति। अहं एवं वदामि, हे माणवक श्वः भोजनार्थं त्वम् आगच्छ इति वदामि। भोजनार्थं श्वः त्वम् आगच्छ इति यत् मम वाक्यं तज्जन्य बोधः चतुर्णामपि भवतु पञ्चानामपि भवतु, परन्तु बोधः अस्य भवतु इति यस्य विषये इच्छा अस्ति स एव संबोध्य। अन्येषां भवतु वा न भवतु वा इति अन्यदेतत्। तथा च संबोध्यत्वं संबोधन विभक्तेः अर्थः। तत्रापि पश्यन्तु, तत्रापि एकवचनं द्विवचनं बहुवचनम् इति प्रभेदः वर्तते एव। एवं सामान्यतः मया उक्तमस्ति, स्त्री प्रत्ययः यत्र भवति तत्र स्त्रीत्वं द्योत्यम् इति वैयाकरणाः वदन्ति। तथैव स्त्री प्रत्यय प्रकरणे आरम्भे उक्तमस्ति। नैयायिकाः अपि तथैव वदन्ति, परन्तु तत्र स्त्रीत्वं किं रूपम् इत्यादि विचारः इदानीं मास्तु। यतः तटी इत्यत्र स्त्री प्रत्ययः भवति, परन्तु स्त्रीत्वं तटस्य अस्ति वा? किं नाम स्त्रीत्वं, किं नाम पुंस्त्वं, किं नाम नपुंसकत्वम्, इदं सर्वं शास्त्रे अभिहितं वा न वा? शब्दनिष्ठः तादृशलिङ्गविशेषः कश्चन वर्तते इति वदन्ति दार्शनिकाः। अन्ये च तत् नेच्छन्ति। इदं सर्वं तु तत्र ग्रन्थे अवश्यं वर्तते। अहम् इदानीं मुख्यं विषयं वदामि। सुप्तिङौ विभक्ति संज्ञौ स्तः इति वर्तते किल अस्माकं सिद्धान्तकौमुद्यां। तिङ् विभक्तिरपि वर्तते। तिङ् नाम 18 प्रत्ययाः, 9 प्रत्यय समाहारः भवति, 18 संख्याया भवति। तिप्तस्थि सिप्तस्थ विप्वस्मस् इति 9 परस्मैपदे ता आतां च था साथां ध्वम् ईड् वहि महिङ् इति अन्ते ङकारः वर्तते। आदौ ति अस्ति इति कृत्वा तिङ् इति प्रत्याहारः भवति। भवतु अत्र एतस्मिन् विषये बहु न वदामि, परन्तु ति इत्यस्ति किल, वर्तमाने लट् भवति, तदनन्तरं तिप् भवति। तत्र तिप् तु सर्वत्र भवति। भवति इत्यत्रापि तिप् अस्ति, अन्यत्रापि तिप् अस्ति। बभूव इत्यत्र तु लकारस्यैव आदेशाः परस्मैपदानाम् इति सूत्रेण भवति, आदेशाः भवन्ति।
तत् त्यजतु। परन्तु तिप्तस्थी सिप्तस्थ इति तु सर्वेषां भवति इति मन्यताम्। गच्छति इत्यत्र गमुधातोः गमनम् अर्थः ति इत्यस्ति किल। ति इत्यस्य तु कर्तृत्वम् अर्थः इति नैयायिकाः वदन्ति वदन्ति। परन्तु तत्र आश्रये तु तिङः स्मृताः इति वैयाकरणानां रीतिः वर्तते। यतः भगवान् पाणिनिः लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रे कर्म लकाराः कर्मणि इत्येव उक्तवान्। कर्तरि इति अध्याक्रियते। लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः इति तत्र सूत्रार्थवर्णनं कृतम् अस्ति। लःकर्मणि च भावे च अकर्मकेभ्यः, अकर्मकेभ्यः भावे कर्तरि च स्युः, सकर्मकेभ्यः कर्मणि कर्तरि च स्युः। कर्तरि कृति इति पूर्वसूत्रात् कर्तरि इति अनुवर्तते इति तत्र व्याख्यानं वर्तते। यथाश्रुतं व्याख्यानमिदं। तत्र उचितम् इदं व्याख्यानं तत्र अनुसरन्तः वैयाकरणाः कर्ता अर्थः, कर्ता नाम कः, कर्तृत्व शक्तिमान् इति वैयाकरण रीतिः। परन्तु आश्रये तु तिङः स्मृताः इत्यपि वर्तते। आश्रयः अर्थः, तिङः आश्रयः अर्थः, कर्तृत्व शक्तिमान् अर्थः, कर्मत्व शक्तिमान् अर्थः इत्यपि वदन्ति। शक्तिः इति कारकस्य अपरं नाम शक्तिः कारकम्। इदमपि कौमुद्यामेव उक्तमस्ति। सप्तमी पंचम्यौ कारक मध्ये इति सूत्रे अर्जुनः क्रोशात् लक्ष्यं विद्यति। क्रोशात् क्रोशेव लक्ष्यं विद्यति इत्यत्र कारक मध्ये इति अस्ति किल। तत्र शक्ति कारकम् इति लिखितम् अस्ति। भवतु आश्रयः अर्थः इति वैयाकरणाः, कर्तृत्वम् अर्थः इति मीमांसकाः नैयायिकाश्च। तत्रापि मीमांसकाः भावना अर्थः इति वदन्ति। भावना नाम कृतिरेव, भावना प्रयत्नः एव इति खण्डदेवाचार्यस्य मतं। भावना अर्थः इति वदन्ति। परन्तु खण्डदेवाचार्याः किं वदन्ति, कर्तापि अर्थः लक्षणया निरूढलक्षणया इति वदन्ति। निरूढलक्षणा नाम लक्षणा भवद्भिः ज्ञायते, शक्यसम्बन्धो लक्षणा। निरूढलक्षणा नाम का इति चेत् निरूढ अनादि तात्पर्य विषयभूता निरूढलक्षणा। तत्र शक्तितुल्या सा। सामान्यतः अनुपत्ति प्रतिसन्धानादिना यः शक्यसम्बन्धः ज्ञायते सः शक्यसम्बन्धः सांप्रतिकलक्षण इति उच्यते। अनादि तात्पर्य लक्षण निरूढ। तत्र मीमांसकाः खण्डदेवाचार्याः निरूढलक्षणया कर्ता अर्थः अत्र उच्यते इति वदन्ति। तेषामयम् आशयः तत्र पचति इत्युक्ते पाककृतिः एव यदि अर्थः, कृतिमान् यदि नार्थः, तर्हि कीदृशः पाचकः इति प्रश्नः न भवति। यतः धर्मिणः अज्ञाने धर्मविशेषप्रश्नः कथं भवति। सामान्यतः धर्मी ज्ञातः, तर्हि कोऽयं धर्मी इति प्रश्नः भवितुमर्हति। अतः धर्मविशेषप्रश्नानुरोधात् आख्यातस्य तिङः तत्र धर्मिणी निरूढलक्षणा स्वीकर्तव्या इति वदति। लाघवात् अनुशासनात् धर्मविशेषप्रश्नानुरोधाच्च इति भाटरहस्य ग्रन्थः। एवञ्च लाघवं नाम ज्ञायते। लाघवं नाम तत्र धर्मिणः अत्र
भानम् उच्यते चेदेव तत्र निरूढलक्षणया भानम् उच्यते चेत् लाघवम्। अन्यथा धर्मी ज्ञायते इत्युक्तौ तु गौरवम्। अन्यथा ज्ञायते अनन्तरं तावत् प्रश्नः भवति इति कथनं तु गौरवावहम्। शास्त्रं पाणिनीयं वर्तते, अतः तत्र धर्मिणी कर्तरि निरूढलक्षणा स्वीकर्तव्या इति खण्डदेवाचार्यमतं। नैयायिकास्तु आख्यातस्य कर्तृत्वं कृतिः अर्थः इति वदन्ति। व्युत्पत्तिवादे एकं वाक्यम् अस्ति, शिरो कर्तृत्वादिकमेव अर्थः शिरोमणिभिः अत्रैव निर्भरो विहितः इत्युक्तम्। शिरोमणिः रघुनाथ शिरोमणिः, तेन आख्यात विचारः इति कश्चन ग्रन्थः पृथक् कृतः वर्तते। शिरोमणिभिः अत्रैव निर्भरः विहितः इति गदाधरभट्टाचार्यः लिखति। एवञ्च सामान्यतः अस्माभिः सुबर्थः तिङर्थश्च उक्तः, परन्तु तिङर्थविषये बहु वक्तव्यमस्ति। विध्यर्थकः, लोडर्थक, या तस्य लकारस्य कश्चन अर्थविशेषः भवति। दशलकाराः भवन्ति किल, दशलकाराणामपि कश्चन अर्थविशेषः अपि भवन्ति। सामान्यतः तिङर्थः मया अत्र निरूपितः। समये प्राप्ते अनन्तरं वयं वदामः। श्वः तु अस्माकं मुख्यः विषयः वर्तते। भवन्तः किञ्चित् अध्ययनं कृत्वापि आगच्छन्तु। तत्र समासविषये, समासः इति काचन वृत्तिः, तद्विषये नैयायिकानां वैयाकरणानां मीमांसकानां च अभिप्रायः कः इति श्वः पश्यामि। इदानीम् उपसंहरामि। प्रणमामि आचार्यः, नमांसि। तत्र प्रथमा विभक्ति निरूपण विषये चैत्रः इत्यत्र प्रथमायाः वचनं मात्रम् अर्थः इति भवद्भिः उक्तं। वचन एक संख्या मात्रम् अर्थः। परञ्च यदा वयं वाक्ये यदा प्रयोगं कुर्मः, वनं गच्छति रामः, किम् अत्रापि स एव अर्थः स्वीक्रियते अस्माभिः वाक्येपि। यतोहि एकत्वम् अर्थः आख्यातेनैव उच्यते। तद्वा सत्यम्। इदं तु नैयायिकैरपि पृच्छ्यते। रामः ग्रामं गच्छति इत्यत्र तिङा कर्तृत्वम् उक्तं चेत् पुनः किमर्थं विभक्त्यापि कर्तृत्वं वक्तव्यम् इति किल पृच्छन्ति। तर्हि आख्यातेन एकत्वम् उक्तं चेत् किमर्थं विभक्त्या एकत्वं वक्तव्यम् इति प्रश्नः क्रियते। तत्र ते समादधति आख्यात एकवचनस्य संख्यार्थकत्वे विवदन्ते निष्कर्षानुसारिणः इति। चैत्रेण दृष्टो घटः इति प्रयोगः वर्तते। क्रियापद समभिव्याहारं विनापि प्रयोगः वर्तते। चैत्रेण दृष्टः घटः इति प्रयोगः वर्तते। तत्र तु चैत्रगतम् एकत्वं भाति वा न वा? विभक्त्या एकत्वं भाति। एवञ्च विभक्त्या एकत्वं भाति इति नियतम्, आख्यातेन एकत्वं भाति इति न नियतम् इति एकं समाधानम्। अन्यदपि समाधानम् अस्ति। इदं तु समाधानम् अस्ति एव। तथा यत्र आख्यातस्य यत्र वाक्ये प्रयोगः तत्र प्रथमार्थः किमपि नास्ति इत्येवं स्वीकुर्मः वा? किमपि नास्ति। प्रथम विभक्ते अर्थः कोऽपि नास्ति। वचनस्य अर्थः भवति संख्या नैयायिकमते। तत्र प्रथमा विभक्ति, तत्र संख्या अर्थः। यत्र तत्र व्युत्पत्तिवादे कञ्चित् वाक्यम् अस्ति, प्रथमा विभक्ति निरूपणे तादृशपदं नास्ति, असौ मुख्यविशेष्यत एव भासते इति वर्तते। असौ मुख्यविशेष्यत एव भासते इति कचन पंक्तिरस्ति। संख्या मात्रम् अर्थः। तत्र संख्यापि न स्वीकुर्मः। यत्र आख्यातपदं, यस्मिन् वाक्ये आख्यातपदं वर्तते
तत्र तत् वचन संख्या न आख्यातपदम् अस्ति चेदपि तत्र प्रथमा एकवचनस्य एकत्वार्थकत्वम् अस्ति। एकत्वार्थकत्वं नाम एकत्वबोधकत्वं नाम आख्यातेनापि एकत्वम् उच्यते, प्रथमयापि एकत्वम् उच्यते, परन्तु तयोः एकत्वयोर्मध्ये किम् एकत्वं शाब्दबोधे भासते इति चेत् विभक्तेः यदि एकत्वं तदेव शाब्दबोधे भासते इति नैयायिकरीतिः। रामः कृष्णश्च गच्छतः इति भवतु, तत्र तु एकत्वं न शाब्दबोधे न भासते। रामः कृष्णश्च गच्छतः इत्यत्र तत्र गच्छतः इति द्विवचनमस्ति किल, द्विवचनेन उक्तं द्वित्वमेव भासते रामे कृष्णे च। अस्तु, अन्यः आचार्यः तत्र त्रलन्तशब्दः अधिकरणे शक्तः। किमिति? त्रल् प्रत्ययान्तशब्दः अधिकरणे शक्तः कुत्र तत्र इत्यादिषु। आम्, तत्र अयं सर्वैः ज्ञातः प्रश्नः स्यात्। तत्र प्रश्नः कः इत्युक्ते ग्रामं गच्छति इति स्थले कं गच्छति इति प्रश्नः न क्रियते, कुत्र गच्छति इति प्रश्नः क्रियते। समीचीनं। तत्र एवमस्ति, अयं विषयः नैयायिकग्रन्थेषु नास्ति, व्युत्पत्तिवादे नास्ति, अन्यत्र अहं न जानामि, व्युत्पत्तिवादे नास्ति। भाटर् अस्य वर्तते अस्य प्रश्नस्य समाधानं। इदानीं मैं अयोध्या में गया हूँ, जनाः वदन्ति हिंदी भाषायां दिल्ली में गया हूँ इति वदन्ति। तत्र मैं इति शब्दः तत्र सप्तमी विभक्ति द्योतकः शब्दः भाषायाम् अपि वर्तते चेत् तत्र अयं खण्डदेवाचार्यः वदति उभयमपि साधु इति वदति। सप्तम्यपि साधु भवति, द्वितीया अपि साधु। अत्र कुत्र गच्छति इति प्रश्नः क्रियते। इति सप्तमी तात्पर्येण, सप्तमी ग्रामे गच्छति, इदानीम् उत्तरं वक्तव्यं। कुत्र गच्छति? ग्रामे गच्छति। ग्रामे गच्छति इत्यस्य ग्रामस्य अन्तः गच्छति इति नार्थः। ग्रामं प्रति गच्छति इत्यर्थे ग्रामे गच्छति इति प्रयोगः साधु। परन्तु कं गच्छति इति प्रयोगस्तु सर्वत्र लिख्यते। सः प्रयोगस्तु सः कं गच्छति इति प्रश्नप्रयोगस्तु दृश्यते, अन्यत्र न दृश्यते। लोके प्रयोगस्तु एवं वर्तते, कुत्र गच्छति इति लोके प्रयोगः यः वर्तते तद्विषये खण्डदेवाचार्येण उक्तं, तस्य प्रयोगस्यापि साधुत्वम् उक्तम्। भवद्भिः आधेयता इत्यस्य तद्वृत्ति इति प्रतिपादितं खलु? आधेयत्वं नाम आधेयत्वम् इति समीचीनः शब्दः। आधेयस्य भावः आधेयत्वं। वृत्तित्वम् इत्युक्तौ वृत् धातुः वर्तते किल, तत्र अतः मया वृत्तित्वम् इति प्रसिद्धम् इति कृत्वा उक्तमस्ति। बहु श्रमेण निर्वाक्यं। कथम् इति चेत् ग्रामवृत्तित्वम् इत्युक्तौ ग्रामे वृत्तिः, वृत्तिर्नाम वृत् धातोः उपरि तिन् प्रत्ययः, वर्तनम् इत्यर्थः। ग्रामे वर्तनं यस्य ग्रामवृत्ति तस्य भावः ग्रामवृत्तित्वम् इति वक्तव्यं। तत्र तु भवति केवलं वृत्तित्वम् इति प्रयोगस्तु किञ्चित् कष्टेन साधनीयः। अतः मया आधेयत्वम् इति प्रयोगः उक्तः। कर्मणः आश्रय तत्र अर्थद्वयं प्रतिभासते। कर्मणः क्रियाजन्य फलाश्रयत्वं कर्मत्वम्। एवमेव अर्थद्वयं न प्रतिपाद्यते। तत्र क्रियाजन्य फलाश्रयत्वं कर्मत्वम् इत्यत्र विवादः नास्ति कस्यापि, परन्तु अर्थवर्णनकाले ग्रामं गच्छति, ग्रामे यत् फलमस्ति तत् फलानुकूल व्यापारं करोति इति किल अर्थः। ग्रामे यत् फलं संयोगः वर्तते तत् संयोगानुकूल व्यापारं करोति इति किल अर्थः। तत्र आश्रयत्वेन कर्मणः आश्रयत्वेन एवं फलस्य आश्रयः ग्रामः। रिवर्स् क्रियते चेत् ग्रामवृत्ति संयोगः।
ग्रामनिष्ठं फलम् हा, निष्ठत्वम् इति वृत्तित्वम् आधेयत्वम् इत्युच्यते एवमाचार्य। हा। अन्यत् किमपि प्रष्टव्यमस्ति वा? मन्येऽहं प्रथमा विभक्तेः संख्या इत्येव अर्थः इति भवद्भिः उक्तं तद् अस्माकं वैयाकरणानां कृते न समीचीनं प्रतिभाति यतोहि समीचीनं प्रतिभाति भगवता पाणिनिना प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति यत् सूत्रे भणितं तेन इत्थं सूच्यते भवति इत्यत्र तिप् प्रत्ययेन एकत्वम् अवश्यम् उच्यते किन्तु लिङ्गस्य बोधः तस्मात् प्रत्ययात् तिप् प्रत्ययात् न भविष्यति अतः प्रातिपदिकस्योपरि यत् यः सुप्रत्ययः संयुज्यते तेन सुप्रत्ययेन लिङ्गादीनाम् अर्थानाम् अपि बोधः भविष्यति यतोहि ते अर्थाः परिमाणादि अर्थाः लिङ्गाद्य अर्थाः तिप् प्रत्ययेन न बोध्यते इति अस्माकं मतिः तत् समीचीनमेव तत्र कौमुद्यां द्रोणो व्रीहिः इत्यादिकम् उदाहरणमस्ति वचनम् इत्यस्य संख्या इत्यर्थवर्णनं कृतमस्ति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे तत्र वैयाकरणा एव पाणिनिमतानुसारिणः सर्वं त्यक्त्वा लिङ्गपरिमाणवचनम् इत्यस्ति किल एतत् सर्वं त्यक्त्वा प्रातिपदिकार्थमात्रे प्रथमा इति लिखन्ति पाणिनिमतम् वररुचिः तदपि त्यजति किल अभिहितकारकवाचिनी प्रथमा अभिहिते प्रथमा इति कात्यायन वार्तिकम् अनन्तरं पञ्चकं प्रातिपदिकार्थः बहवः पक्षाः तत्र वैयाकरणानामेव अस्ति बहवः पक्षाः वैयाकरणानां मते एव सन्ति तर्हि नैयायिकैः तत्र दृश्यते एते पक्षाः सन्ति वा अस्तु अस्माकं पक्षः एवं तत्र तथा न तत्र पाणिनिसूत्रं किन्तु भवतां सविधे मया उच्यते पाणिनिसूत्रं तावत् सर्वात्मना परिपाल्यते खण्डदेवाचार्येण भाष्ये बहु आदरः तस्य वर्तते गदाधरभट्टाचार्यस्तु तादृशः नास्ति तस्य तु पाणिनिसूत्रमेव शर्ववर्मसूत्रमिति एकमस्ति अन्यानि सूत्राणि सः उदाहरति शर्ववर्मणा सूत्रिता इति लिखति तत्र पाणिनेः विषये तस्य महान् आदरः अस्ति तत्र तु संशयः नास्ति भाष्यस्य विषये तु आदरः अस्ति वा न जाने यतः भाष्यं तु न प्रमाणयति भाष्यं खण्डदेवाचार्यस्तु भाष्ये बहु वेत्ता अस्तु तेषां रीतिः वर्तते एकदर्शनेन अन्यस्य दर्शनस्य खण्डनमिति तु नास्ति रीतिः तथा वर्तते अस्तु अन्यत् किमपि अस्ति वा आश्रयशब्दं तत्र उच्चार्य व्याकरणपक्षे कश्चन विक्षेपः भवद्भिः कृतः एकवारं आश्रयः न आश्रये तु तिङ् स्मृताः इत्यस्ति किल केवलम् आश्रयः अर्थः इति एकः पक्षः परन्तु कर्तृत्वशक्तिमान् कर्मत्वशक्तिमान् इति व्याख्यानं कुर्वन्ति कर्मत्वशक्तिमान् इत्युक्ते इतोपि वैशद्यं भवति इदमेव मया उक्तमस्ति अन्यत् किमपि पक्षद्वयम् अस्ति आश्रयत्वम् इत्यस्य व्यापाराश्रयः फलाश्रयः इत्येवं व्याख्यानं कुर्वन्ति सत्यं परन्तु व्यापार फल इत्यादिकं तु तिङः अर्थः इति नोक्तं फलव्यापारयोस्तु धातुः अस्ति तयोः वाच्ययोः धातुरस्ति अनेकेपि न सन्ति किल नमस्ते गुरुवर्यः मम एकः प्रश्नः द्विकर्मकविषये किमपि उच्यते वा रामः सीताय लक्ष्मणं फलं ददाति इत्यत्र कर्मपदद्वयोः किञ्चित् भेदः अस्ति किल
रामः सीतायै सीतायै लक्ष्मणं फलं ददाति इति प्रयोगः तथा नास्ति। न कर्तुं शक्यते वा? तद् द्विकर्मकं न, द्विकर्मकं तु अजां ग्रामं नयति, अजां ग्रामं नयति इति। तत्र द्विकर्मकविषये महान् विचारः वर्तते। तत्र एवमस्ति, अकथितञ्च इति सूत्रमस्ति। अकथितञ्च गां दोग्धी पयः इति उदाहरणं तत्र। तत्र ये अपादानत्वादिकं यदा न विवक्षितं भवति, अकथितम् अकथितं न विवक्षितम्, अपादानत्वादिकं यदा न विवक्षितं तदानीं विभक्तिर्भवति, द्वितीया विभक्तिर्भवति। तत्र पश्यतु, गां दोग्धि पयः, क्षीरं पयः क्षीरं, क्षीरं दोग्धि। कस्मात् कस्याः दोग्धि? गोः दोग्धि। गोः क्षीरं दोग्धि इति वक्तव्ये गोः यत् अपादानत्वम् अस्ति तद् अपादानत्वम् अविवक्षित्वा अयं गाम् इति द्वितीयां प्रयुङ्क्ते। तद् अकथितकर्म इत्युच्यते, अकथितञ्च इति। तद् सः कश्चन महान् विषयः वर्तते। किं भवति? अपादानत्वादिभिन्नधातुप्रतिपाद्यान्वयि धर्म, धातुप्रतिपाद्यान्वयि धर्मावच्छिन्नस्य इति किमपि उक्तमस्ति व्युत्पत्तिवादे। दुह्याच पच रुधिप्रच्छिब्रू चा शासुजि मत्मुषा कर्मयुक्त स्यात् अकथितं तथा स्यात् निहृकृष्वहाम् इति श्लोकः वर्तते। तत्रापि प्रयोगविषये क्लेशः सन्ति। गां दोग्धि पयः, तत्र कर्मणि प्रयोगे गौः दुह्यते पयः, गौः अप्रधानं कर्म, अप्रधाने दुहादीनाम् इति वर्तते। परन्तु अजां ग्रामं नयति इत्यत्र अजा ग्रामं नीयते। अजा तु प्रधानकर्म, प्रधानकर्मणि आख्येये लादीनाहुः द्विकर्मणाम् इति वदन्ति। अयं कश्चन महान् विषयः। परन्तु द्विकर्मकस्थले एवं भवति, अन्यस्य कर्म अन्यस्य वस्तुनः अपादानत्व संप्रदानत्वादिकं भवति किल, तत् यदा न विवक्ष्यते तदानीं तत्रापि कर्मप्रत्ययः द्वितीया विभक्तिर्भवति। धन्यवादः गुरुवर्य। नमस्कारः। अस्तु वा उमामहेश्वर, बहवः गताः। अस्तु, नमस्कारः।